जय जगन्नाथ देवेश नीलाचल निवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमं। रथारूढं महाविष्णुं बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरम्। नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं। सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं भजे भक्तार्तिनाशनम्। रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः। चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरम्। जयतुनन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः। भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः। नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः। रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति। भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणासिन्धो त्राहि मां पुरुषोत्तम। बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं वन्दे मोक्षप्रदायकम्। यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितं। नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे। यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति। जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम्। जय जगन्नाथ देवेश नीलाचल निवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम्। रथारूढं महाविष्णुं बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरम्।
भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं जगन्नाथं भजे भक्तार्तिनाशनं रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरम् जयतु नन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणासिन्धो त्राहि मां पुरुषोत्तम बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं जगन्नाथं वन्दे मोक्षप्रदायकम् यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितं नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम् जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम् रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरं नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं जगन्नाथं भजे भक्तार्तिनाशनं रथयात्रा महोत्सवः सर्वपापप्रणाशनः
ध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणा सिन्धो त्राहि मां पुरुषोत्तम बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं वन्दे मोक्षप्रदायकम् यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितं नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम् जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम् रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरं नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं सुभद्रां मध्यसंस्थां तां बलभद्रं महाबलं जगन्नाथं भजे भक्तार्तिनाशनं रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः
विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणा सिन्धो त्राहि मां पुरुषोत्तम बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं वन्दे मोक्षप्रदायकम् यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितं नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम् जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम् रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरं नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं सुभद्रां मध्यसंस्थां तां बलभद्रं महाबलं जगन्नाथं भजे भक्तार्तिनाशनं रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरम् जयतुनन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः
रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद् भक्तस्य निश्चितं। नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे। यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति। जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम्। जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम्। रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरम्। नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं। सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं जगन्नाथं भजे भक्तार्तिनाशनम्। रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः। चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरम्। जयतु नन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः। भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः। नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः। रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति। भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणासिन्धो त्राहि मां पुरुषोत्तम। बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं जगन्नाथं वन्दे मोक्षप्रदायकम्। यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद् भक्तस्य निश्चितं। नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे। यः
प्रयच्छति। जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम्। जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम्। रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगदीश्वरम्। नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं। सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं भजे भक्तार्तिनाशनम्। रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः। चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरम्। जयतुनन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः। भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः। नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः। रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति। भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणासिन्धो त्राहि मां पुरुषोत्तमम्। बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं वन्दे मोक्षप्रदायकम्। यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितम्। नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे। यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति। जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमम्। जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमम्।
जगदीश्वरं नीलाद्रिशिखरस्थं त्वां करुणासागरं विभुं भक्तरक्षाकरं नित्यं वन्दे देवं जनार्दनं सुभद्रां मध्ये संस्थां तां बलभद्रं महाबलं जगन्नाथं भजे भक्तार्तिनाशनं रथयात्रा महोत्सवः सर्वपापप्रणाशनः दर्शनात् स्पर्शनादेव भवबन्धविमोचनः चक्रधारं गदापाणिं पीताम्बरधरं हरिं नीलमेघनिभं देवं वन्दे श्रीजगदीश्वरं जयतु नन्दिघोषोऽयं तालध्वजश्च शोभनः दर्पदलनरथश्चैव मङ्गलं लोकदायकः भक्ताः प्रेमसमायुक्ताः रज्जुभिर्नयन्ति रथं येषां भक्त्या प्रसन्नोऽसौ तान् पालयति केशवः नीलाचलाधिपं देवं विश्वनाथं सनातनं सर्वलोकैकनाथं तं भजे भक्तिपरायणः रथयात्रां समालोक्य हरिनामपरायणः सर्वदुःखविनिर्मुक्तः विष्णुलोकं स गच्छति भक्तवत्सल गोविन्द वासुदेव जनार्दन अनन्त करुणा सिन्धो त्राहि मां पुरुषोत्तम बलभद्रं महावीर्यं सुभद्रां शुभदां शिवां जगन्नाथं वन्दे मोक्षप्रदायकं यस्य रथस्य दर्शनं पावनं पुण्यवर्धनं सर्वतीर्थफलप्राप्तिः भवेद्भक्तस्य निश्चितं नीलाद्रिपते देवेश भक्ताभीष्टप्रदायक आयुरारोग्यसम्पत्तिं देहि मे करुणानिधे यः पठेत् भक्तिभावेन स्तुतिमेतां समाहितः तस्य गेहे सदा लक्ष्मीः भक्तिर्वृद्धिं प्रयच्छति जय जगन्नाथ स्वामी नयनपथगामिन भवसागरतातारं पाहि मां पुरुषोत्तमं जय जगन्नाथ देवेश नीलाचलनिवासिनं भक्तानुग्रहकर्तारं वन्दे पुरुषोत्तमं रथारूढं महाविष्णु बलभद्र सुभद्रया लोकानुग्रहकर्तारं नमामि जगद्गुरुं।